महालक्ष्मी अष्टकम। महालक्ष्मी स्तोत्र का जो भी श्रद्धा भक्ति भाव से पाठ करता है उसे समस्त सिद्धियों की प्राप्ति तथा खोया हुआ धन पुनः प्राप्त होता है। सभी पाप नष्ट हो जाते हैं। दो समय प्रातः सायंकाल पाठ करने से धन धान्य आदि की प्राप्ति होती है। तीन समय प्रातः मध्याह्न सायंकाल त्रिकाल संध्या में पाठ करने से शत्रुओं का नाश होता है। महालक्ष्मी की उस पर सदैव कृपा बनी रहती है। नमस्ते अस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ति सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासने स्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत स्थिते जगन्मातर महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेन् भक्तिमान् नरः सर्वसिद्धिं प्राप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन् नित्यं महापातकनाशनं द्विकालं यः पठेन् नित्यं धनदानसमन्वितः त्रिकालं यः पठेन् नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन् नित्यं प्रसन्ना वरदा शुभा। महालक्ष्मी अष्टकम। महालक्ष्मी स्तोत्र का जो भी श्रद्धा भक्ति भाव से पाठ करता है उसे समस्त सिद्धियों की प्राप्ति तथा खोया हुआ धन पुनः प्राप्त होता है। सभी पाप नष्ट हो जाते हैं। दो समय प्रातः सायंकाल पाठ करने से धन धान्य आदि की प्राप्ति होती है। तीन समय प्रातः मध्याह्न सायंकाल त्रिकाल संध्या में पाठ करने से शत्रुओं का नाश होता है। महालक्ष्मी की उस पर सदैव कृपा बनी रहती है। नमस्ते अस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ति सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासने स्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते। सुरभूषिते जगत स्थिते जगन्मातर् महालक्ष्मी नमोऽस्तु महालक्ष्म्यष्टकं स्तोत्रं यः पठेन् भक्तिमान् नरः सर्वसिद्धिं प्राप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन् नित्यं महापातकनाशनं द्विकालं यः पठेन् नित्यं धनदानसमन्वितः त्रिकालं यः पठेन् नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन् नित्यं प्रसन्ना वरदा शुभा। महालक्ष्मी अष्टकम। महालक्ष्मी स्तोत्र का जो भी श्रद्धा भक्ति भाव से पाठ करता है उसे समस्त सिद्धियों की प्राप्ति तथा खोया हुआ धन पुनः प्राप्त होता है। सभी पाप नष्ट हो जाते हैं। दो समय प्रातः सायंकाल पाठ करने से धन धान्य आदि की प्राप्ति होती है। तीन समय प्रातः मध्याह्न सायंकाल त्रिकाल संध्या में पाठ करने से शत्रुओं का नाश होता है। महालक्ष्मी की उस पर सदैव कृपा बनी रहती है। नमस्ते अस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ति सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासन स्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर् महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत स्थिते जगन्मातर् महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेन् भक्तिमान् नरः सर्वसिद्धिं प्राप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन् नित्यं महापातकनाशनं द्विकालं यः पठेन् नित्यं धनदानसमन्वितः त्रिकालं यः पठेन् नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन् नित्यं प्रसन्ना वरदा शुभा। महालक्ष्मी अष्टकम। महालक्ष्मी स्तोत्र का जो भी श्रद्धा भक्ति भाव से पाठ करता है उसे समस्त सिद्धियों की प्राप्ति तथा खोया हुआ धन पुनः प्राप्त होता है। सभी पाप नष्ट हो जाते हैं। दो समय प्रातः सायंकाल पाठ करने से धन धान्य आदि की प्राप्ति होती है। तीन समय प्रातः मध्याह्न सायंकाल त्रिकाल संध्या में पाठ करने से शत्रुओं का नाश होता है। महालक्ष्मी की उस पर सदैव कृपा बनी रहती है। नमस्ते अस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ति सदा देवी महालक्ष्मी नमोऽस्तु। नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासन स्थिते देवी परब्रह्म स्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत स्थिते जगन्मातर महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेन् भक्तिमान् नरः सर्वसिद्धिं प्राप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन् नित्यं महापातकनाशनं द्विकालं यः पठेन् नित्यं धनदानसमन्वितः त्रिकालं यः पठेन् नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन् नित्यं प्रसन्ना वरदा शुभा। महालक्ष्मी अष्टकम। महालक्ष्मी स्तोत्र का जो भी श्रद्धा भक्ति भाव से पाठ करता है उसे समस्त सिद्धियों की प्राप्ति तथा खोया हुआ धन पुनः प्राप्त होता है। सभी पाप नष्ट हो जाते हैं। दो समय प्रातः सायंकाल पाठ करने से धन धान्य आदि की प्राप्ति होती है। तीन समय प्रातः मध्याह्न सायंकाल त्रिकाल संध्या में पाठ करने से शत्रुओं का नाश होता है। महालक्ष्मी की उस पर सदैव कृपा बनी रहती है। नमस्ते अस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ति सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासन स्थिते देवी परब्रह्म स्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत स्थिते जगन्मातर महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेन् भक्तिमान् नरः सर्वसिद्धिं प्राप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन् नित्यं महापातकनाशनं द्विकालं यः पठेन् नित्यं धनदानसमन्वितः त्रिकालं यः पठेन् नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन् नित्यं प्रसन्ना वरदा शुभा। महालक्ष्मी अष्टकम। महालक्ष्मी स्तोत्र का जो भी श्रद्धा भक्ति भाव से पाठ करता है उसे समस्त सिद्धियों की प्राप्ति तथा खोया हुआ धन पुनः प्राप्त होता है। सभी पाप नष्ट हो जाते हैं। दो समय प्रातः सायंकाल पाठ करने से धन धान्य आदि की प्राप्ति होती है। तीन समय प्रातः मध्याह्न सायंकाल त्रिकाल संध्या में पाठ करने से शत्रुओं का नाश होता है। महालक्ष्मी की उस पर सदैव कृपा बनी रहती है। नमस्ते अस्तु महामाये। श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ति सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासने स्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत स्थिते जगन्मातर महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेन् भक्तिमान् नरः सर्वसिद्धिं प्राप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन् नित्यं महापातकनाशनं द्विकालं यः पठेन् नित्यं धनदानसमन्वितः त्रिकालं यः पठेन् नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन् नित्यं प्रसन्ना वरदा शुभा। महालक्ष्मी अष्टकम। महालक्ष्मी स्तोत्र का जो भी श्रद्धा भक्ति भाव से पाठ करता है उसे समस्त सिद्धियों की प्राप्ति तथा खोया हुआ धन पुनः प्राप्त होता है। सभी पाप नष्ट हो जाते हैं। दो समय प्रातः सायंकाल पाठ करने से धन धान्य आदि की प्राप्ति होती है। तीन समय प्रातः मध्याह्न सायंकाल त्रिकाल संध्या में पाठ करने से शत्रुओं का नाश होता है। महालक्ष्मी की उस पर सदैव कृपा बनी रहती है। नमस्ते अस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ति सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासने स्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत स्थिते जगन्मातर महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेन् भक्तिमान् नरः सर्वसिद्धिं प्राप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन् नित्यं महापातकनाशनं द्विकालं यः पठेन् नित्यं धनदानसमन्वितः त्रिकालं यः पठेन् नित्यं। महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा। महालक्ष्मी अष्टकम। महालक्ष्मी स्तोत्र का जो भी श्रद्धा भक्ति भाव से पाठ करता है उसे समस्त सिद्धियों की प्राप्ति तथा खोया हुआ धन पुनः प्राप्त होता है। सभी पाप नष्ट हो जाते हैं। दो समय प्रातः सायंकाल पाठ करने से धन धान्यादि की प्राप्ति होती है। तीन समय प्रातः मध्याह्न सायंकाल त्रिकाल संध्या में पाठ करने से शत्रुओं का नाश होता है। महालक्ष्मी की उस पर सदैव कृपा बनी रहती है। नमस्ते अस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ति सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासने स्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत स्थिते जगन्मातर महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेन् भक्तिमान् नरः सर्वसिद्धिं प्राप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन् नित्यं महापातकनाशनं द्विकालं यः पठेन् नित्यं धनदानसमन्वितः त्रिकालं यः पठेन् नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा। महालक्ष्मी अष्टकम। महालक्ष्मी स्तोत्र का जो भी श्रद्धा भक्ति भाव से पाठ करता है उसे समस्त सिद्धियों की प्राप्ति तथा खोया हुआ धन पुनः प्राप्त होता है। सभी पाप नष्ट हो जाते हैं। दो समय प्रातः सायंकाल पाठ करने से धन धान्यादि की प्राप्ति होती है। तीन समय प्रातः मध्याह्न सायंकाल त्रिकाल संध्या में पाठ करने से शत्रुओं का नाश होता है। महालक्ष्मी की उस पर सदैव कृपा बनी रहती है। नमस्ते अस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ति सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासने स्थिते देवी परब्रह्मस्वरूपिणी। परमेशि जगन्मातर् महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरी देवी नानालङ्कारभूषिते जगत स्थिते जगन्मातर् महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेन् भक्तिमान् नरः सर्वसिद्धिं प्राप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन् नित्यं महापातकनाशनं द्विकालं यः पठेन् नित्यं धनदानसमन्वितः त्रिकालं यः पठेन् नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन् नित्यं प्रसन्ना वरदा शुभा। महालक्ष्मी अष्टकम। महालक्ष्मी स्तोत्र का जो भी श्रद्धा भक्ति भाव से पाठ करता है उसे समस्त सिद्धियों की प्राप्ति तथा खोया हुआ धन पुनः प्राप्त होता है। सभी पाप नष्ट हो जाते हैं। दो समय प्रातः सायंकाल पाठ करने से धन धान्य आदि की प्राप्ति होती है। तीन समय प्रातः मध्याह्न सायंकाल त्रिकाल संध्या में पाठ करने से शत्रुओं का नाश होता है। महालक्ष्मी की उस पर सदैव कृपा बनी रहती है। नमस्ते अस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ति सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासन स्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर् महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरी देवी नानालङ्कारभूषिते जगत स्थिते जगन्मातर् महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेन् भक्तिमान् नरः सर्वसिद्धिं प्राप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन् नित्यं महापातकनाशनं द्विकालं यः पठेन् नित्यं धनदानसमन्वितः त्रिकालं यः पठेन् नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन् नित्यं प्रसन्ना वरदा शुभा। महालक्ष्मी अष्टकम। महालक्ष्मी स्तोत्र का जो भी श्रद्धा भक्ति भाव से पाठ करता है उसे समस्त सिद्धियों की प्राप्ति तथा खोया हुआ धन पुनः प्राप्त होता है। सभी पाप नष्ट हो जाते हैं। दो समय प्रातः सायंकाल पाठ करने से धन धान्य आदि की प्राप्ति होती है। तीन समय प्रातः मध्याह्न सायंकाल त्रिकाल संध्या में पाठ करने से शत्रुओं का नाश होता है। महालक्ष्मी की उस पर सदैव कृपा बनी रहती है। नमस्ते अस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते। नमस्ते गरुडारूढे कोलासुरभयङ्करी शङ्खचक्र गदाहस्ते महालक्ष्मी नमोऽस्तु ते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी। महालक्ष्मी नमोऽस्तु ते। सिद्धि बुद्धि प्रदे देवी भुक्ति मुक्ति प्रदायिनी मंत्रमूर्ति सदा देवी महालक्ष्मी नमोऽस्तु ते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योग सम्भूते महालक्ष्मी नमोऽस्तु ते। स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासन स्थिते देवी परब्रह्म स्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तु ते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत स्थिते जगन्मातर महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेन् भक्तिमान् नरः सर्वसिद्धिं प्राप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन् नित्यं महापातकनाशनं द्विकालं यः पठेन् नित्यं धनदानसमन्वितः त्रिकालं यः पठेन् नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन् नित्यं प्रसन्ना वरदा शुभा।